श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा। दशकं 98 निष्कल ब्रह्म उपासनम्। यस्मिन्नेतद्विभातं यत इदमभवत् येन चेदं ययेतत् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा। यो वाचां दूरदूरे पुनरपि मनसां यस्य देवा मुनीन्द्राः नो विद्युस्तत्त्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणं। जन्माधो कर्म नाम स्फुटमिह गुणदोषादिकं वानयस्मिन् लोकानामूतये यः स्वयम् अनुभजते तानि मायानुसारी। बिभ्रत् शक्तिररूपोऽपि च बहुतररूपो वभाति अद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। गुरुवायूरप्पा शरणं। नो तिर्यञ्जन्न मर्त्यं न च सुरम् असुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जातिं गुणमपि सदसद्वापि ते रूपमाहुः। शिष्टं यत्स्यान्निषेधे सति निगमशतैः लक्षणावृत्तितस्तत् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। गुरुवायूरप्पा शरणं। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियाद्यैः अपि सकलजगत् स्वप्नसङ्कल्पकल्पम्। भूयः संहृत्य सर्वं कमठ इव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। गुरुवायूरप्पा शरणं। शब्दब्रह्मेति कर्मेत्यनुरिति भगवन् काल इत्यालपन्ति त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम्। वेदान्तैर्यत्तु गीतं पुरुषपरचिदात्माभिधं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणं। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा धत्ते यासावविद्या गुणफणिमतिवत् विश्वदृश्यावभासम्। विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यः त्रुटनपरशुतामेति तस्मै नमस्ते। गुरुवायूरप्पा शरणं। भूषासु स्वर्णवद्वा जगदि घटशरावादिके मृत्तिकावत् तत्त्वे सञ्चिन्त्यमाने स्फुरदि तदधुनाप्यद्वितीयं वपुस्ते। स्वप्नद्रष्टुप्रबोधे तिमिरलयविधौ जीर्णरज्जोश्च तद्वत् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणं। यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तथान्ये यद्भीताः पद्मजाद्याः पुनरुचितबलीन् आहरन्तेऽनुकालम्। येनैवारोपिता प्राङ् निजपदमपि ते च्यावितारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम्। गुरुवायूरप्पा शरणं। त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रीशानामैक्यरूपं त्रिभिरपि निगमैः गीयमानस्वरूपम्
तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजे त्वां गुरुवायूरप्पा शरणं सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगणव्यञ्जनाधारभूतं निर्मूलं निर्मलं तन्निरवधि महिमोल्लासि निर्लीनमन्तः निस्सङ्गानां मुनीनां निरुपमपरमानन्दसान्द्रप्रकाशं गुरुवायूरप्पा शरणं दुर्वारं द्वादशारं त्रिशतपरिमिळत् षष्टिपर्वाभिवीतं सम्भ्राम्यत् क्रूरवेगं क्षणमनुजगदाच्छिद्य सन्धावमानं चक्रं ते कालरूपं व्यथयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौघात् गुरुवायूरप्पा शरणं सर्वत्र गोविन्दनामसङ्कीर्तनं गोविन्द गोविन्द श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः।